स्वतः प्रशान्तोऽपि तदाहृताशयः स्वधर्मम् उत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः तद्धौ भवन्नाम युते सुतेरतिम्. Now again let us repeat. स्वतः प्रशान्तोऽपि तदाहृताशयः स्वधर्मम् उत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः तद्धौ भवन्नाम युते सुतेरतिम्. Now let us sing line by line slowly. स्वतः प्रशान्तोऽपि तदाहृताशयः स्वधर्मम् उत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः तद्धौ भवन्नाम युते सुतेरतिम्. Now again let us sing line by line slowly. स्वतः प्रशान्तोऽपि तदाहृताशयः स्वधर्मम् उत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः तद्धौ भवन्नाम युते सुतेरतिम्. Now let us sing the full sloka slowly. स्वतः प्रशान्तोऽपि तदाहृताशयः स्वधर्मम् उत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः तद्धौ भवन्नाम युते सुतेरतिम्. Now again let us repeat the full sloka. स्वतः प्रशान्तोऽपि तदाहृताशयः
स्वधर्मम् उत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः तथौ भवन्नाम युते सुते रतिम्. Now let us practice how we should sing in the Parayanams. This version will be little bit faster, okay? स्वतः प्रशान्तोऽपि तदाहृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः तथौ भवन्नाम युते सुते रतिम्. सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा. गुरुवायूरप्पा चरणम्.